अभिषेकपद्धतिः सप्तमी पाहिनः पादुकेयस्याहां विधास्यन्नभिषेचनम् अभिषेचनिकं भाण्डं चक्रे रामः प्रदक्षिणम् पाहिनः पादुकेयस्याहां विधास्यन्नभिषेचनम् अभिषेचनिकं भाण्डं चक्रे रामः प्रदक्षिणम् राघवस्य चरणौ पदावनी प्रेक्षितुं त्वदभिषेकमीशतुः अभिषेचनिकभाण्डसन्निधौ यत्प्रदक्षिणगतिशनैर्ययौ मूर्धाभिषिक्तैर्नियमेन बाह्यौ विचिन्त्य नूनं रघुनाथपादौ रत्नासनस्थां मणिपादुके त्वां रामानुजन्मा भरतोऽभ्यषिञ्चत् भ्रातुं नियोगेऽप्यनिवर्तमानं राज्याभिषेकं च परित्यजन्तम् रामानुजौ तौ ननु पारतन्त्र्यात् उभावुभाभ्यां भवती जिगाय निवेश्य रङ्गेश्वरपादरक्षे भद्रासने सादरमभ्यषिञ्चत् वशीवसिष्ठो मनुवंशजानां महीक्षितां वंशपुरोहितस्त्वां कृताभिषेका भवती यथावत् रङ्गेशपादावनिरत्नपीठे गङ्गानिपातस्न पितां सुमेरोः अतिथ्यका भूमिमथश्चकार वसिष्ठमुख्यैर्विहिताभिषेकां राज्यासने रामनिवेशयोग्ये तुष्टावरङ्गेश्वरपादरक्षे प्राचेतसस्त्वां प्रथमः कवीनां रक्षोवधार्थं मणिपादरक्षे रामात्मनो रङ्गपतेः प्रवासे रक्षोपकाराद्भवती वितेने राजन्वतीं कोसलराजधानीं प्राप्ताभिषेका मणिपादरक्षे प्रतापमुग्रं प्रतिपद्यमाना शशासपृथ्वीं भवती यथावत् साकेतसिंहासनसार्वभौमी दशाननादीन् मणिपादरक्षे जिगीषतो दशरथेर्वियोगात् जातोपतापात्त्वयि संप्रयुक्तैः तीर्थोदकैरुच्छ्वसिता धरित्री अध्यासितं मनुमुखैः क्रमशो नरेन्द्रैः आरोप्य देवि भवतीं तपनीयपीठम् राज्याभिषेकमनघं मणिपादरक्षे रामोचितं तव वशं भरतो वितेने स्नेहेन देवि भवतीं विषये भिषिञ्चत् द्विसप्तसङ्ख्यभुवनोदरदीपरेखां जातं रघुद्वह दिवाकरविप्रयोगात् अन्धं तमिश्रमहरद्भरतः प्रजानाम् हस्तापचेयपुरुषार्थफलप्रसूतेः मूलं पदावनि मुकुन्दमहीरुहस्त्वं छायाविशेषमदिशद्यदसौ प्रजानाम् आवर्जितैस्त्वयि शुभैरभिषेकतोयैः अह्नाय रामविरहात् परिखिन्नवृत्तेः आश्वासनाय भवती मणिपादरक्षे तीर्थाभिषेकमपदिश्य वसुन्धरायाः चक्रे तदा समुचितं शिशिरोपचारम् मालिन्यमाश्रितवती मणिपादरक्षे पङ्केन केकयसुता कलहोत्थितेन शुद्धिं परामधिजगाम वसुन्धरेयम् त्वत्तः क्षणान्निपतितैरभिषेकतोयैः आवर्जितं मुनिगणेन जगद्विभूत्यै तोयं पदावनि तदा त्वयि मन्त्रपूतं मूलावसेकसलिलं निगमद्रुमाणां शापोदकं च समभूत् क्षणदाचराणां विप्रोषिते रघुपतौ भवती यथार्हं मान्ये पदे स्थितिमतीमनुवंशजानाम् आत्मन्यथर्वनिपुणैः प्रहितैः प्रजानाम् अश्रुण्यपास्यदभिषेकजलप्रवाहैः प्रायो विशोषितरसा पतिविप्रयोगात् पर्याकुलीकृतसमुद्रपयोधरागौः
अम्बत्वदीयमभिषेकपयः पिबन्ति धेनुर्बभूव जगतां धनधान्यदुग्ध्रीं वृत्ते यथावदभिषेकविधौ बभासे पश्चात्तवाम्ब भरतेन धृतः किरीटः आकस्मिकस्वकुलविप्लवशान्तिहर्षात् प्राप्तस्त्विषामिव पतिर्मणिपादुके त्वाम् मनुवंशपुरोहितेन मन्त्रैः अभिमन्त्र्य त्वयि पादुके प्रयुक्तम् अभिषेकजलं क्षणेन राज्ञां शमयामास समुत्थितान् प्रतापान् पादपादुपहृता रघुद्वहात् आलवालमिव पीठमाश्रिता अभ्यषेचि भवती तपोधनैः पारिजातलतिकेव पादुके अलघुभिरभिषेकव्यापृतैरम्बुभिस्ते दिनकरकुलदैन्यं पादुके क्षालयिष्यन् सकलु कमलयोने सूनुराधत्तमन्त्रेषु अधिकनियमयोगां शक्तिमातर्वणेषु दिनकरकुलजानां देवि पृथ्वीपतीनां निरुपतिमधिकारं प्राप्नुवत्यां भवत्याम् अजनिषत समस्ताः पादुके तावकीन स्नपनसनिलयोगान् निम्नगास्तुङ्गभद्राः तव विधिवदुपात्ते सार्वभौमाभिषेके भरतसमयविद्भिः पादुके मन्त्रिमुख्यैः त्वदवधि निजकर्मस्थायिनीनां प्रजानां प्रथमयुगविशेषाः प्रादुरासन् विचित्राः अवसितनिपुशब्दानन्वभूस्त्वं तदानीं रघुपतिपदरक्षे लब्धराज्याभिषेका चलितभुजलतानां चामरग्राहिणीनां मणिवलयनिनादैर्मेदुरान् मन्त्रघोषान् समुचितमभिषेकं पादुके प्राप्नुवत्यां त्वयि विनिपतितानां देवितीर्थोदकानां ध्वनिरनुगतमन्त्रस्सीदतां कोसलानां शमयितुमलमासीत् सङ्कुलानार्तनादान् द्विषदनुविधेयं देवि राज्याभिषेकं भरतैव यदि त्वं पादुकेनान्वमंस्ताः कथमिव रघुवीरः कल्पयेदल्पयत्नः त्रिचतुरशरपादैस्तादृशं देवकार्यं कतिचन पदपद्मस्पर्शसौख्यं त्यजन्ति व्रतमतुलमथास्त्वं वत्सरान् सावधाना रघुपतिपदरक्षे राक्षसैस्त्रासितानां रणरणकविमुक्तं येन राज्यं सुराणाम् अथर्वोपज्ञं ते विधिवदभिषेकं विदधतां वसिष्ठादीनामप्युपचितचमत्कारभरयां त्वदास्थान्यारङ्गक्षितिरमणपादावलि तदा लघीयस्यो जाता रघुपरिषदाहो पुरुषिकाः अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वं क्व वा विशेषः क्षमा समेतानाम् अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वं क्व वा विशेषः क्षमा समेतानाम् इति अभिषेकपद्धतिः समाप्ता।